नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोत्मुकम् वीर्याणि प्रवाचय्य पार्थिवानि विममे रजागुंसि योऽस्कभायदुत्तरगुं सधस्थम् विचक्रमाणस्त्रेधारुगाय विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्य प्रेष्ठो विष्णोऽस्योरसि विष्णो ध्रुवमसि वै विष्णवमसि विष्णवे त्वा तदस्य प्रियमभिवासो अस्याम् नरो यत्र देवय भो मदन्ति गुरुक्रमस्य सखि बन्धुरिच्छा विष्णोः पदे परमे मद्भवुत्सह प्रदद्विष्णस्तव ते वीर्याय मृगान भीमः कुचरा गिरिष्टाः यस्योरिषत्रिषु विक्रमणेषु अधिक्षिजन्ति भुवनानि विश्वा परामात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णादेवत्वम् परमस्य वित्से विचक्रमे पृथिवी मेघयेताम् क्षेत्राय विष्णुर्मनुषदशस्यन् ध्रुवदो अस्य गीरयो जना सह पुरक्षितिगम् सुजनिमाचकार त्रिर्देवः पृथिवी मेघयेताम् विचक्रमे सतच्च संमहित्वा प्रविष्णुरस्तु तमसस्तबीजान् त्रैषग्रिह्यस्य स्थविरस्य नाम अथ देव अवन्तु नायथो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् सबोढमस्य पागुम् सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो स्मृतानि पश्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमम् पदगम् सदा पश्यन्ति सूरयः दिवेव चक्षुरादतम् तद्विप्रासो विपञ्जवो जागृवागुम् सत्स्वमिन्धत् विष्णोर्यत्परमम् पदम्